ओम श्री गणेश शारदा कृप्य नम हर ओ जय श्री महाकाल आपला रुद्र प्रशिक्षणाचा पहिला दिवस आज आपण पहिल्या अध्यायामध्ये श्लोकाला प्रारंभ करत आहोत ओम श्री गणेश शारदा कृप्य नम हर ॐ श्रीसरस्वत्यै नमः श्रीगुरुभ्यो नमः श्रीशम्भसदाशिवाय नमः हराह ओम् सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव गौरीपतेर्थेन्द्रियुगं स्मरामि ॐ गजाननं भूतगणादिसेवितं कपित्थजम्बोफलसारभक्षितम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् ॐ शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं सर्वविघ्नोपशान्तये ॐ गुरुवे सर्वलोकानां भिषजे भवरोगिणा निधये सर्वविद्यानां दक्षिणान्मूर्तये नमः ॐ विघ्नेश विघ्नेशविधिमात्थाण्डचन्द्रेन्द्रोपेन्द्रवन्दितः नमो गणपतेस्तुभ्यं ब्रह्मणां ब्रह्मनस्पते सरस्वती नमस्तोभ्यं वरदे कामरूपिणे विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा ॐ ज्योतिर्लिङ्गेषु पूजेषु योऽद्वितीयः प्रकीर्तितः सोऽयं दधातु सौभाग्यं सो मल्लिकार्जुनशङ्करः ॐ नमस्ते शारदा देवि काश्मीरपुरनिवासिने त्वामहं प्रार्थये देवि विद्यादानं तु देहि मे ॐ कस्तूरे तिलकाञ्चितेन्दु विलसात् प्रोद्भासि करपूरत्र भीश्रचूर्णकपुरा मोदोल्यसद्वेटिका लोलापाङ्गतरङ्गतैर्नरजकृपा सारेर्णदानन्दिनी श्री भगवती, श्रीशैल्यस्थलवासिनीं भगवतीं श्रीमातरं भावये श्रीमातरं भावये कुरङ्गं गिरिमात्तरङ्गम् शृङ्गारिताङ्गं गिरिजानुसङ्गं मुरुधेन्दुगङ्गं शिरसा नमामि शिरसानमामि शिरसा नमामि मुखं करोति वाचालं पङ्खुं लङ्घयते गिरिं यत्कृपातमहं वन्दे मरुळाराध्याञ्जगद्गुरू ॐ पञ्चाननक्तनोद्धूतान् पञ्चाक्षरमणोपमान् पञ्चसूत्रकृतो वन्दे पञ्चाचार्यान् जगद्गुरु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरं नेत्रम्बके गौरी नारायणि नमोऽस्तु ते ॐ वक्रतुण्डमहाकाय सूर्यकोटिशमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गुरुरब्रह्मा गुरुरविष्णो गुरुरदेवो महेश्वर गुरुः परब्रह्म तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः अतः द्वादश ज्योतिर्लिङ्गस्तोत्रम् ॐ सौराश्य सोमनाथञ्च श्रीशैलमल्लिकार्जुनम् उच्चैन्या महाकालम् ओङ्कारमलेश्वरं परल्यां वैक्षणाथञ्च ढाकिन्या सेतुबन्दे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशम् त्र्यम्बकं गौतमे तटे हिमालये तु केदारम् धृष्णे शन्तु शिवालये एतानि च्योतिर्लिङ्गानि सायं प्रातस्पटे नरः सप्त जन्म पापं स्मरणेन विनश्यति ॐ अथ अष्टदश शक्तितीर्थस्तोत्रम् ॐ लङ्कायां शाङ्करे देवी कामाक्षि काञ्चिकापुरे प्रध्युम्ने सिंहला देवी चामुण्डीकंसपठने अलम्पुरे जोगुलाम्बा श्रीशैलराम्बिका कोलापुर्य महालक्ष्मी माहुर्यामेकवेनिका उज्जयिन्या महाकाले पीठायां पुरुहोतिका ओठाने गिरिजादेवी माणिक्यां चित्रकूटके हरिक्षेत्रे कामरूपा प्रयागे माधवीश्वरे ज्वालायां वैष्णवे देवी गया मङ्गल्यगौरिका वाराणशां विशालाक्षे काश्मीरे च सरस्वती वाघर्ता विव सम्प्रोक्त वाघर्ता प्रतिपत्तये जगदपितरो वन्दे पार्वती परमेश्वरो पार्वती परमेश्वर जय मङ्गलं जय नमः पार्वतीवदे शिवहर हर महादेवा महाकालेश्वर भगवान की जय ओम शांति शान्ति शान्तिः